उपलक्षणलक्षण्यो लक्ष्मीमान् समितिञ्जयः। निक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानमिताशनः। उद्भवक्षोभणो देव श्रीधर्मः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परब्धे परमस्पष्टः तुष्टः पुष्टशुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिपदां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवक्रतुः। हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुभदोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो।